कक्षा षष्ठी चतुर्थः पाठः अभ्यासकार्याणि चलन्तु पठामः। चतुर्थः पाठः सर्वे सन्तु निरामयाः अर्थात सभी निरोग रहें। एतस्य पाठस्य वयम् अद्य अभ्यासकार्यं कुर्मः। अत्र लिखितम् अस्ति एक पदेन उत्तरत, अर्थात एक पद में हमें यहाँ पर उत्तर लिखने होंगे। शुद्धं विकल्पं चित्वा उत्तरत। कक्षायां कः प्रविशति? तो कक्षायाम् आचार्यः प्रविशति। अत्र लेखनीयम् आचार्यः। कक्षायां कः प्रविशति? आचार्यः। कक्षायाम् आचार्यः प्रविशति। अग्रे असन्दीपः केन पीडितः आसीत्? असन्दीपः केन पीडितः आसीत्? तो ज्वरेण। केन पीडितः? ज्वरेण, अर्थात बुखार से पीड़ित था, ज्वरेण। अत्र भविष्यति ज्वरेण। चरकसंहितायाः लेखकः कः? चरकसंहिता ग्रन्थः आसीत्, तस्य लेखकः कः? तो लेखकः महर्षि चरकः। चरकसंहितायाः लेखकः कः? महर्षि चरक। अत्र चरकसंहिता एतस्य नाम एव चरकसंहिता अस्ति, अतः भवान् स्मरतु कि चरकसंहितायाः लेखकः महर्षि चरक अस्ति। चरकसंहितायाः लेखकः चरक। चलतु। जलं कदा विषं भवति? जलं कदा विषं भवति? जल कदा विष के समान होता है? तो भोजनान्ते। उत्तरम किं भविष्यति? भोजनान्ते। कस्मात् पूर्वं जागरणीयम? किससे पहले जागना चाहिए? कस्मात्? तो सूर्योदयात्। कस्मात् पूर्वं जागरणीयम? सूर्योदयात्। पूर्णवाक्येन उत्तरत। अग्रे पूर्णवाक्येन उत्तरत। आयुर्वेदः किं कथयति? आयुर्वेद क्या कहता है? चलतु पश्यामः। स्वस्थं भोजनं स्वस्थं जीवनम् एतत् आयुर्वेदं कथयति। स्वस्थं भोजनं स्वस्थं जीवनम्। अग्रे केन शरीरं स्वस्थं मनः च प्रसन्नं भवति? आयुर्वेदस्य नियमानां पालनं करिष्यामः, स्वस्थाः प्रसन्नाः च भविष्यामः। आयुर्वेदस्य नियमानां पालनं करिष्यामः, स्वस्थाः प्रसन्नाः च भविष्यामः। अग्रे शीतकाले कानि द्रव्याणि आवश्यकानि? शीतकाल अर्थात सर्दियों में कौन सा पानी आवश्यक होता है? शीतकाले उष्णानि द्रव्याणि आवश्यकानि। शीतकाले उष्णानि द्रव्याणि आवश्यकानि। अग्रे शौचादिकं कृत्वा कीदृशानि आसनानि कर्तव्यानि? उत्तरं भविष्यति शौचादिकं कृत्वा सरलानि योगासनानि कर्तव्यानि, पश्चात् प्राणायामं च अवश्यं कर्तव्यम् इति। भोजनान्ते किं न पातव्यम्? भोजनान्ते किं न पातव्यम्? भोजन के बाद क्या नहीं पीना चाहिए? तर्हि किं न पातव्यम्? भोजनान्ते कदापि जलं न पातव्यम्। भोजनान्ते कदापि जलं न पातव्यम्। भोजनान्ते जलम विषम। क्यों नहीं पीना चाहिए भोजन के जल? जब ये प्रश्न होगा तो होगा भोजनान्ते विषम बारी, क्योंकि भोजन के बाद जल विष के समान होता है। तृतीयः प्रश्नः शुद्धक कथनानां समक्षम आम, अशुद्धक कथनानां समक्षम च न इति लिखता। जो शुद्ध हैं उनके सामने आम, और जो अशुद्ध हैं उनके सामने न, ऐसा लिखना है। कथम एकम उदाहरणम अत्र दातव्यम अस्ति।
पश्यतु आचार्यः स्वास्थ्य विषये चर्चां करोति। करोति या न, आम या न, तो आम, आम करोति। स्वस्थं भोजनम एव स्वस्थं जीवनम अस्ति। आम किं भविष्यति अत्र, आम, अत्रापि आम भविष्यति। द्वितीयः प्रश्नः, एतस्यापि उत्तरम् आम। तृतीयः, प्रातः काले प्राणायामम् अवश्यमेव कर्तव्यम्। कर्तव्यं न कर्तव्यं, कर्तव्यम् अर्थात आम, अत्रापि किं भविष्यति, आम। हाँ, प्रातः काले कदापि योगासनानि न कर्तव्यानि। तो अत्र किं भविष्यति, अत्र भविष्यति न, अत्र भविष्यति न। अग्रे अन्तिमः, आयुर्वेदे व्यायाम विषये चर्चा न अस्ति। तो एतस्यापि उत्तरं न भविष्यति। किमर्थम्, आयुर्वेदे व्यायाम विषये चर्चा अस्ति। चतुर्थः, पाठाधारेण विशेष्यैः सह मेलनं कुरुत। पाठ के आधार पर विशेषण और विशेष्यों के साथ मेलनं कुर्मः। कथं मेलयामः वयं, तो प्रियाः शिष्याः, प्रियाः शिष्याः, उष्णानि द्रव्याणि, उष्णानि द्रव्याणि, चत्वारि सूत्राणि, सरलानि आसनानि। एवञ्च भवन्तः अत्र लिखतु। प्रियाः, अत्र किं भविष्यति, प्रियाः, अत्र लेखनीयं पुस्तके, प्रियाः। अत्र लिखतु शिष्याः, सम्यक्तया भवन्तः लिखन्तु पुस्तके, शिष्याः, सम्यक्तया पुस्तके लेखनीयं। शिष्याः, अत्र तालव्यषकार भविष्यति, शिष्याः। अग्रे पञ्चमः प्रश्नः अस्ति, मञ्जूषातः उचितं पदं चित्वा स्थूलपदानि आधृत्य प्रश्ननिर्माणं कुर्मः। मञ्जूषातः भवति एषा मञ्जूषातः, मञ्जूषा मतलब कोष्टक, मञ्जूषातः कोष्टक, मञ्जूषातः। तो अत्र मञ्जूषातः किं किं लिखितम् अस्ति, एकवारं वयं पठामः। कस्य, किं, कस्मिन्, कः, के। तो कथं प्रश्न निर्माणं भविष्यति, एकवारं ध्यातव्यम्। अत्र किस प्रकार से प्रश्न निर्माण किए जाते हैं वह यहाँ पर ध्यान देना है। एक उदाहरण के द्वारा यहाँ समझाया गया है। यथा भोजने अमृतम वारी, भोजन के बाद जल, भोजन के समय जल अमृत के समान होता है। भोजने अमृतम किम, तो भोजने अमृतम वारी, भोजने अमृतम किम, भोजने अमृतम वारी। एवं च छात्राः अभिवादनं कुर्वन्ति, तो के, अत्र किं भविष्यति, के भविष्यति, के अभिवादनं कुर्वन्ति। तो भवन्तः अत्र लिखन्तु, पूर्णवाक्यं भवन्तः स्वयमेव लिखन्तु, के। अग्रे किं भविष्यति, कक्षायाम् असन्दीपः न दृश्यते, कक्षा में असन्दीपः न दृश्यते। तो कः न दृश्यते, असन्दीपस्य, असन्दीपः यत्र लिखितम् अस्ति एतस्य स्थाने कः आगच्छति, किम् आगच्छति, कः। अत्र लिखतु कः, कः न दृश्यते इति, कः न दृश्यते। अग्रे ग, आयुर्वेदस्य जनकः चरकः आसीत्। तो प्रश्न कथं निर्माणं करणीयम्, इसका प्रश्न कैसे बनाना है कि आयुर्वेद के जो जनक थे चरक थे। आयुर्वेद के जनक कौन थे, चरक। तो आयुर्वेदस्य स्थाने अत्र लेखनीयं कस्य जनकः चरकः आसीत्। आयुर्वेदस्य स्थाने किं भविष्यति, कस्य, षष्ठी। भवन्तः अपि एतत् सम्यक्तया ध्याने स्थापयतु कि जहाँ पर जौन सी विभक्ति आप हटाएंगे वहाँ पर जब प्रश्न निर्माण करेंगे तो सामान्यतया वही विभक्ति वहाँ लगाएंगे। जैसे यहाँ आयुर्वेदस्य, पश्यतु एक बारम, आयुर्वेदस्य, अत्र षष्ठी अस्ति, अत्र कस्य होगा। यहाँ पर कस्य जनकः चरकः आसीत्, प्रश्न निर्माणं किं भविष्यति, कस्य, कस्य। अन्तिमः, आयुर्वेदे व्यायाम विषये चर्चा अस्ति। तो कस्मिन्
व्यायाम विषये चर्चा अस्ति। कस्मिन् किं भविष्यति अत्र कस्मिन्, अत्र लिखितम् अस्ति कस्मिन्, भवन्तः लिखन्तु अत्र कस्मिन्। एवं च सर्वत्र एव लेखनीयं कस्मिन्। मञ्जूषातः स्वयमेव पठित्वा चिन्तयित्वा च वयम् एतत् अभ्यासकार्यं कुर्मः।